श्री विष्णु अष्टोत्तर शतनामावलिः। ॐ विष्णवे नमः। ॐ जिष्णवे नमः। ॐ वषट्काराय नमः। ॐ देवदेवाय नमः। ॐ वृषाकपये नमः। ॐ दामोदराय नमः। ॐ दीनबन्धवे नमः। ॐ आदिदेवाय नमः। ॐ आदितेस्तुताय नमः। ॐ पुण्डरीकाय नमः। ॐ परानन्दाय नमः। ॐ परमात्मने नमः। ॐ परात्पराय नमः। ॐ परशुधारिणे नमः। ॐ विश्वात्मने नमः। ॐ कृष्णाय नमः। ॐ कलिमलापहारिणे नमः। ॐ कौस्तुभोद्भासितोरस्काय नमः। ॐ नराय नमः। ॐ नारायणाय नमः। ॐ हरये नमः। ॐ हराय नमः। ॐ हरप्रियाय नमः। ॐ स्वामिने नमः। ॐ वैकुण्ठाय नमः। ॐ विश्वतोमुखाय नमः। ॐ हृषीकेशाय नमः। ॐ अप्रमेयात्मने नमः। ॐ वराहाय नमः। ॐ धरणीधराय नमः। ॐ वामनाय नमः। ॐ वेदवक्ताय नमः। ॐ वासुदेवाय नमः। ॐ सनातनाय नमः। ॐ रामाय नमः। ॐ विरामाय नमः। ॐ विरजाय नमः। ॐ रावणारये नमः। ॐ रमापतये नमः। ॐ वैकुण्ठवासिने नमः। ॐ वसुमते नमः। ॐ धनदाय नमः। ॐ धरणीधराय नमः। ॐ धर्मेशाय नमः। ॐ धरणीनाथाय नमः। ॐ ध्येयाय नमः। ॐ धर्मभृतावराय नमः। ॐ सहस्रशीर्षाय नमः। ॐ पुरुषाय नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रपादे नमः। ॐ सर्वगाय नमः। ॐ सर्वविदे नमः। ॐ सर्वाय नमः। ॐ शरण्याय नमः। ॐ साधुवल्लभाय नमः। ॐ कौसल्यानन्दनाय नमः। ॐ श्रीमते नमः। ॐ रक्षसः कुलनाशकाय नमः। ॐ जगद्धर्ताय नमः। ॐ जगज्जेताय नमः। ॐ जनार्तिहराय नमः। ॐ जानकीवल्लभाय नमः। ॐ देवाय नमः। ॐ जयरूपाय नमः। ॐ जलेश्वराय नमः। ॐ क्षीराब्धिवासिने नमः। ॐ क्षीराब्धितनया वल्लभाय नमः। ॐ शेषशायिने नमः। ॐ पन्नगारिवाहनाय नमः। ॐ विष्ठरश्रवसे नमः। ॐ माधवाय नमः। ॐ मधुरानाथाय नमः। ॐ मुकुन्दाय नमः। ॐ मोहनाशनाय नमः। ॐ दैत्यारिणे नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ अच्युताय नमः। ॐ मधुसूदनाय नमः। ॐ सोमसूर्याग्निनयनाय नमः। ॐ नृसिंहाय नमः। ॐ भक्तवत्सलाय नमः। ॐ नित्याय नमः। ॐ निरामयाय नमः। ॐ शुद्धाय नमः। ॐ नरदेवाय नमः। ॐ जगत्प्रभवे नमः। ॐ हयग्रीवाय नमः। ॐ जितरिपवे नमः। ॐ उपेन्द्राय नमः। ॐ रुक्मिणीपतये नमः। ॐ सर्वदेवमयाय नमः। ॐ श्रीशाय नमः। ॐ सर्वाधाराय नमः। ॐ सनातनाय नमः। ॐ सौम्याय नमः। ॐ सौम्यप्रदाय नमः। ॐ स्रष्टे नमः। ॐ विश्वक्सेनाय नमः। ॐ जनार्दनाय नमः। ॐ यशोदातनाय नमः। ॐ योगिने नमः। ॐ योगशास्त्रपरायणाय नमः। ॐ रुद्रात्मकाय नमः। ॐ रुद्रमूर्तये नमः। ॐ राघवाय नमः। ॐ मधुसूदनाय नमः।